सर्वेभ्यः श्रोतृभ्यः नमो नमः। साप्ताहिकी इत्येतस्मिन् कार्यक्रमे भवतां समेषां स्वागतम्। अहमस्मि कार्यक्रमस्योद्घोषिका ऋचा झा। आगच्छन्तु अस्य साप्ताहिकी कार्यक्रमस्य प्रारम्भं कुर्मः सुभाषितेन, यत् प्रस्तौति अस्माकं सहयोगी दीपक सोलंकी। जीवनोपवने सत्यं शीलं च कुसुमद्वयं रात्रिन्दिवं वसन्तस्य सौरभ्यं तनुते सताम्। अधुना क्रमो वर्तते अग्रिमस्य प्रसङ्गप्रभागस्य, यत्र अद्य भाति मे भारतम् इति गीतमादाय उपस्थितौ स्तः निधि जतिनौ। भाति मे भारतम्, भाति मे भारतम्, भूतले भाति मे नारतम् भारतम्। भाति मे भारतम्, भाति मे भारतम्, भूतले भाति मे नारतम् भारतम्। मानवा मानितम्, दानवा बाधितम्, निर्जराराधितम्, सज्जना साधितम्। पंडितैः पूजितम्, पक्षिभिः कूजितम्, भूतले भाति मे नारतम् भारतम्। भाति मे भारतम्, भाति मे भारतम्, भूतले भाति मे नारतम् भारतम्। यस्य सन्दृश्य सन्दृश्य शोभानवा, यस्य संस्मृत्य संस्मृत्य गाथानवा। रोमहर्षो नृणाम् जायते वै सताम्, भूतले भाति तन्मामकम् भारतम्। भूतले भाति तन्मामकम् भारतम्। अहो अति सुन्दरम्। श्रोतृवृन्दाः, सम्प्रति सप्ताहस्य प्रमुखाः वार्ताः आदाय उपस्थिता अस्ति साधना शर्मा। आगच्छन्तु जानीमः साप्ताहिकी वार्ताः। मार्ग परिवहन राज्य मंत्री नितिन गडकरी प्रोक्तवान् यत् अस्य वर्षस्य अन्ते उत्तममार्गाणां कारणात् लॉजिस्टिक इति दरः अपचित्य 9% एव भविता। इस्राएल मन्त्रिमण्डलेन गाजा नगरे आक्रमणस्य प्रधानमन्त्रिणः नेतन्याहु इत्यस्य प्रस्तावः स्वीकृतः। कनाडा ओपन टेनिस क्रीडायां विक्टोरिया बोको महिलैकल स्पर्धायां श्रेष्ठां नाओमी ओसाकां पराजित्य प्रथमं WTA 1000 विजितम्। अयि अध्ययनशीलाः श्रोतारः, साप्ताहिकी वार्तानन्तरं पुनः उपस्थिताहं ज्ञानविज्ञानप्रभागमादाय। एतस्मिन् अनुभागे वयं विशेषज्ञान् संस्कृतभाषया उत वा भारतीयपरम्परया सम्बद्धान् जनान् च आमन्त्रयामः, येषाम् अनुभवेभ्यः विचारेभ्यः च नवदृष्टिं प्रेरणां च प्राप्नुमः। अयं प्रभागः विशेषतया तेभ्यः श्रोतृभ्यः लाभप्रदः वर्तते ये संस्कृतभाषायां साहित्ये उत वा शास्त्रे गहनं गवेषणं कर्तुम् इच्छन्ति। तर्हि आगच्छन्तु शृण्मः अद्यतनीयः विशिष्टः संवादः अस्माकं सहयोगिना पुनीत त्रिपाठिना सह। नमो नमः। आकाशवाण्याः संस्कृत साप्ताहिकीति कार्यक्रमे अद्य अस्माभिः सह संवादाय समुपस्थिताः सन्ति कुमार भास्कर वर्मा संस्कृत पुरातन अध्ययन विश्वविद्यालयस्य सर्वदर्शन विभागाध्यक्षः, परीक्षा नियन्त्रक प्रभारी च एवं संस्कृत भारत्याः ईशान क्षेत्रस्य संगठन मंत्री डॉक्टर रंजीत कुमार तिवारी महोदयाः। महाभागाः, आकाशवाण्याः अस्मिन् कार्यक्रमे हार्दं स्वागतम्। धन्यवादः महोदय। नमस्करोमि। संस्कृत सप्ताहस्य मंगलकामनः। महोदय, सर्वदर्शन इत्यस्मिन् विषयक्षेत्रे नाना शास्त्रपरम्पराः प्रचलिताः सन्ति। शङ्कराचार्यैः मण्डनमिश्रेण अन्यैश्च आचार्यैः विकसितायाः परम्परायाः संक्षेपेण परिचयं प्रयच्छन्तु। सर्वदर्शन इत्यस्मिन् क्षेत्रे भारतभूमौ प्राचीनकालादारभ्य विविधाः शास्त्रपरम्पराः सुव्यवस्थिताः, यथा वेदान्त, मीमांसा, सांख्य, योग, न्याय, वैशेषिक, बौद्ध, जैनादयः। अत्र आद्य भगवत्पाद आचार्य शङ्कराचार्यः अद्वैत वेदान्ते ब्रह्मैकमेव सत्यं जगन्मिथ्या जीवब्रह्मणो अभेदः इति
प्रतिपादयन् ब्रह्मसूत्र गीता उपनिषद्भाष्यैः परम्परां स्थिरीकृतवान्। मण्डनमिश्र मीमांसाया गाम्भीर्यं ज्ञानमार्गेण संयोज्य ब्रह्मसिद्धि इत्यादि ग्रन्थैः विशेषं योगदानम् अकरोत्। रामानुजाचार्यः विशिष्टाद्वैतदर्शने भक्ते प्रधानत्वं, मध्वाचार्यः द्वैते जीवेश्वरयोः नित्यभेदं, वल्लभाचार्यः शुद्धाद्वैतं, निम्बार्काचार्यः अद्वैताद्वैतम् आस्थाय स्वस्वतत्त्वानि प्रतिष्ठापितवन्तः। एवं सर्वदर्शनपरम्परा एकस्मिन् वृक्षे शाखा इव विकसिताः, ये भारतवर्षस्य दार्शनिकवाङ्मये अद्यापि गौरवकारणभूताः सन्ति। दर्शनेषु षड् मुख्य दर्शनानि सन्ति, यथा सांख्य, योग, न्याय, वैशेषिक, मीमांसा, वेदांत। एतेषु सांख्य दर्शन विशेषतः कस्मात् विशिष्टं मन्यते? षड् दर्शनानां मध्ये सांख्यदर्शनं प्राचीनतमं सुव्यवस्थित तत्त्वमीमांसायुक्तं च इति विद्वद्भिः स्वीक्रियते। अस्य प्रवर्तकः महर्षि कपिलः, यस्य उपदेशः सांख्यसूत्रे तथा ईश्वरकृष्णप्रणीतायां सांख्यकारिकायां व्यवस्थित रूपेण उपलभ्यन्ते। सांख्यदर्शनस्य मूलतत्त्वं द्वे एव परमार्थतत्त्वे इति। प्रथमः पुरुषः यः चैतन्यस्वरूपः नित्यः अकर्ता भोक्ता केवलं साक्षी स्वरूपः अस्ति। द्वितीयः अस्ति प्रकृतिः या अचेतना अनादिः त्रिगुणात्मिका सर्वव्यापिनी जगत्कारणभूता च अस्ति। जगत्सृष्टौ प्रकृतिः कारणं, पुरुषः तु तद्दर्शनमात्रे स्थितः। तत्त्वक्रमः 24 तत्त्वानि भवन्ति, यथा प्रकृतेः महत् तथा बुद्धि, पुनः मनः, पंचज्ञानेन्द्रियाणि, पंचकर्मेन्द्रियाणि, पंचतन्मात्राणि, पंचमहाभूतानि च उत्पद्यन्ते। एषा कार्यकारणभावानुसारः विकासः अतीव युक्तिसङ्गतः अस्ति। दर्शनस्यास्य विशेषताः सन्ति यत् ईश्वर अनपेक्षता, मोक्षसाधनाय ईश्वरस्य अनिवार्यत्वं सांख्यदर्शनं न स्वीकरोति, केवलं तत्त्वविवेकज्ञानमेव उपायः। द्वितीयमस्ति तार्किक संगति, अनुभव अनुमान शास्त्र समर्थनं च संगतं, तत्त्वसंख्या कार्यकारणवादः त्रिगुण सिद्धान्त च सुसम्बद्धा सन्ति। योग संबद्ध दर्शनम् अस्ति इति पतंजलि योग दर्शनं सांख्य तत्त्वानि स्वीकरोति, भेदः योगः ईश्वरं स्वीकरोति, सांख्यं न स्वीकरोति। अनुभवाधारित दृष्टि अस्ति। संसार दुख निवारणम्, आत्मानं प्रकृते विविक्तं ज्ञातुं, जीवन मोक्ष प्राप्ति इत्येतत् प्रयोजनं वर्तते। सांख्य दर्शनं केवलं दार्शनिक समीक्षा न, अपितु जगत्सृष्टेः जीवजीवनस्य मोक्ष मार्गस्य च एकं वैज्ञानिक सदृशं विश्लेषणात्मक दर्शनमस्ति। अन्येषां दर्शनानां मूलाधारभूतं स्वातन्त्र्येण च मोक्षोपायः इति एतस्य वैशिष्ट्यं वर्तते। अस्मिन् समये सर्वत्र संस्कृतसप्ताहः आचर्यते, अतः संस्कृतसप्ताहस्य महत्त्वं भवन्तः किम् अभिप्रेत्य मन्यन्ते? अहं वक्तुम् इच्छामि महोदय यत् संस्कृतसप्ताहः केवलं भाषायाः स्मरणमात्रं न, अपितु भारतस्य सांस्कृतिक, शैक्षिक, सामाजिक, आध्यात्मिक जागरणाय समर्पितः महोत्सवः अस्ति। संस्कृतसप्ताहस्य ऐतिहासिक सांस्कृतिक महत्त्वमस्ति यत् संस्कृतं वेदपुराणकाव्यादि शास्त्रवाङ्मयस्य मूलं वर्तते। सप्ताहेन एतेषां संरक्षण पुनरुत्थाने प्रेरणा लभ्यते। द्वितीयमस्ति शैक्षिक प्रेरणादानं, श्लोकपाठ स्पर्धा, निबन्धलेखनं, नाट्यप्रदर्शनम् इत्यादिना विद्यार्थिनां भाषाज्ञानं, साहित्यरुचिः, वाक्चातुर्यं वर्धते। पुनः अस्ति सामाजिक जागरणं, संस्कृत मूलक सांस्कृतिकायोजनैः सामाजिक समरसता, एकात्मभावः च सुदृढ्यते। आधुनिकोपयोगिता, कंप्यूटर भाषा, योग, आयुर्वेद, पर्यावरण विचार इत्यादौ संस्कृतस्य सामयिकी प्रयोजनीयता स्मर्यते। अन्तिमे अस्ति आध्यात्मिक बोधः, वसुधैव कुटुम्बकं, सर्वे भवन्तु सुखिनः इत्यादि वाक्यैः मानवता पोष्यते। तर्हि वयं वक्तुं शक्नुमः यत् संस्कृतसप्ताहः भाषाजागरणं, सांस्कृतिक पुनरुत्थानं, शैक्षिक विकासं, सामाजिक एकताम्, आध्यात्मिक संवर्धनं च एकत्र साधयति। संस्कृतभाषायाः अध्ययनात् मानवजीवने कः लाभः? संस्कृताध्ययनं केवलं भाषापाठः न,
किन्तु सर्वाङ्गीण मानव विकासाय एकः सुदृढ मार्गः वर्तते। महोदय, अस्मात् अध्ययनात् मानव जीवने बहवः लाभाः प्राप्यन्ते। प्रथमः बौद्धिक लाभः। संस्कृत अध्ययनेन स्मरण शक्ति वर्धनं भवति। संस्कृत पाठेन श्लोक स्मरणाभ्यासः व्याकरण सूत्र स्मरणं च बौद्धिक क्षमतां तीक्ष्णां करोति। संस्कृताध्ययनेन तार्किक शुद्धिः आगच्छति। पाणिनीय व्याकरणस्य न्यायदर्शनस्य च अध्ययनं मस्तिष्के तर्कबुद्धिं विश्लेषणशक्तिं च विकसितं करोति। भाषा संवर्धनं भवति संस्कृताध्ययनेन। संस्कृतस्य शब्द समृद्धि अन्य भाषाणामपि ज्ञानाय वाक् प्रभाववृद्धये च सहायिका भवति। सांस्कृतिक आध्यात्मिक लाभः भवति संस्कृताध्ययनेन। कारणं संस्कृताध्ययनं यदा समाजे भवति तदा परम्पराबोधः आगच्छति। वेद पुराण इतिहास महाकाव्य नाट्यशास्त्रादीनां मर्मज्ञानं केवलं संस्कृतज्ञानेन सम्भवति। मूल्यबोधनं भवति। संस्कृतवाङ्मये निहितानि सार्वभौमसन्देशाः वर्तन्ते। अहिंसा परमो धर्मः, सत्यं वद, धर्मं चर, वसुधैव कुटुम्बकम्। एतादृश मूल्यबोध आगच्छति। जीवन मूल्य प्रबोधनाय संस्कृत भाषा अध्ययनं, संस्कृत साहित्याध्ययनम् अनिवार्य वर्तते। आध्यात्मिक शान्ति निमित्तमपि संस्कृतस्य अध्ययनम् आवश्यकम् अस्ति। उपनिषदादिषु विद्यमानम् आत्मविद्यानिरूपणं ध्यानोपदेशः च अन्तःकरणशुद्धिं मनःशान्तिं च ददाति। व्यवहारिक लाभ अपि भवति संस्कृताध्ययनेन। अन्य भाषा पठन सुलभता भवति। संस्कृताध्ययनात् हिंदी, असमिया, बंगाली, गुजराती, मराठी, कन्नड आदय भारतीय भाषा सरलतया अवगन्तुं शक्यन्ते। एताः संस्कृत भण्डारात् उद्भूताः सन्ति। संस्कृत अध्ययनेन अस्माकं समस्त भारतीय भाषाणां समृद्धिः जायते। संस्कृताध्ययन माध्यमेन विद्यार्थी आयुर्वेद, गणितशास्त्र, खगोलशास्त्र, योग, वास्तुशास्त्र इत्यादि वैज्ञानिक साहित्यस्य अपि ज्ञानं कर्तुं शक्नुवन्ति। वैज्ञानिक चिन्तनं, वैज्ञानिक ज्ञानं संस्कृतं विना पूर्णरूपेण न बुध्यते। आधुनिक उपयोगः अपि संस्कृतभाषा अध्ययनस्य अस्ति। संस्कृतभाषा कम्प्यूटर् भाषायामपि एतद् सम्यक् वर्तते। नेचुरल् लैंग्वेज प्रोसेसिंग, कम्प्यूटेशनल लिंग्विस्टिक्स अद्यापि उपयुज्यते। पुनः नैतिक सामाजिक लाभाय अपि संस्कृताध्ययनम् आवश्यकं वर्तते। चरित्र निर्माणः भवति संस्कृताध्ययनेन। नीतिश्लोकानां, हितोपदेशकथानां, धर्मशास्त्रस्य च अध्ययनं सदाचरणस्य, आत्मसंयमस्य, कर्तव्यनिष्ठाया च प्रेरणां ददाति। सामाजिक समरसता संस्कृतवाङ्मयस्य अध्ययनेन आगच्छति। समाजे एकात्मभाव, सौहार्दं च वर्धते। संस्कृताध्ययनं मानव जीवने स्मृतिबलं, तर्कबुद्धिं, भाषाप्रभावं, सांस्कृतिक गौरवं, नैतिक दृढतां, आध्यात्मिक शान्तिं च ददाति। एषा भाषा केवलम् अतीतानां स्मारकः न, अपि तु भविष्योन्मुख जीवनस्य अमूल्य मार्गदर्शकः अस्ति। बालानां संस्कृत पठनस्य प्रवृत्तिः कथं भवितुं शक्या? महोदय, यत् बालानां संस्कृत पठन प्रवृत्तिः प्रेरणा, सरलता, आनंद इति त्रिश्रुत्या आधारेण विकसितुं शक्यते। प्रथमं सरलीकृत शिक्षणं भवेत्। पंचतंत्रादि बालोपयोगी ग्रंथः, चित्र सहित पाठ्यं, व्याकरण क्रीडा, गीतरूपेण धातुपाठादि व्यवस्था भवतु। आनंदमय पर्यावरणं भवेत्। अध्यापने सरल संवादाभ्यासः भवेत्। संस्कृत गीत, श्लोक, लघु नाटिकानाम् अध्यापनम् आनंदमय पर्यावरणे भवेत्। प्रोत्साहनं भवेत्। छात्राणां पुरस्कार व्यवस्था भवेत्। अभिभावक सहभागिता भवेत्। गृह संवादेषु संस्कृत प्रयोगः स्यात्। आधुनिक साधन यथा मोबाइल अनुप्रयोगः, एनिमेशन, कथामाला, डिजिटल क्रीडा आदि नामपि अध्यापनं सम्यक्तया संस्कृत छात्राणां कृते स्यात्। प्रेरणा दृष्टान्तः अपि भवेत्। संस्कृत विदुषां जीवन कथा, तेषां जीवनोपयोगित्व भावना अपि अध्यापनस्य एकः भागः स्यात्। यदा संस्कृतं बालानां क्रीडा, गीत, कथा, संवादेषु स्वाभाविकतया प्रवहति, तदा सा भाषा तेषां नित्य सहचरी भवति। बालानां संस्कृत पठन प्रवृत्तिः तथा एव सुदृढ़ा भविष्यति यदा अध्ययनं सरलम्, आनन्दमयं, प्रेरणापूर्णम्, आधुनिकतया युक्तं च भविष्यति। यदा संस्कृतं तेषां क्रीडायाः, गीतस्य, कथायाः, संवादस्य च स्वाभाविक भागं भवेत्, तदा सा भाषा तेषां जीवनस्य नित्य सहचरी भविष्यति। धन्यवादः। आचार्य, भवताम् अस्मिन् कार्यक्रमे सहभागित्वेन अस्माकं श्रोतारः ज्ञानवृद्धाः जाताः।
एतदर्थम् अहं पुनीत त्रिपाठी धन्यवादं ज्ञापयामि। धन्यवादः। नमस्कारः। अस्तु, चलामस्तावत् अग्रिमे संस्कृत दिग्दर्शन प्रभागे, यत्र सुषमा कुमारी संस्कृतस्य प्रवर्धनाय जगति अनुष्ठिताः संस्कृत भाषायाः तत्सम्बन्धितानां च वार्ताः प्रस्तौति। श्री सोमनाथ संस्कृत विश्वविद्यालये वैरावले दीक्षान्त समारोहः कुलसचिवस्य प्रोफेसर महेश कुमार मेतरायाः उपस्थितौ आयोजितः। IIM इति भारतीय प्रबन्ध संस्थाने रायपुरे युवलेखकान् उद्बोधयितुम् एकः मञ्चः निर्मितः। अस्य शीर्षको वर्तते यंग इंक इति। केन्द्रीय संस्कृत विश्वविद्यालये वेदव्यास परिसर बलाहरे संस्कृत भारती हिमाचल प्रदेश न्यासद्वारा संस्कृत भाषायाः उत्थानाय संस्कृत शिविरे संस्कृत भाषायाः सम्भाषणं विहितम्। अयि संस्कृत समाराधिकाः अधुना कार्यक्रमस्य अग्रे बालवल्लरी प्रभागे बालानां सुखबोधाय आत्मानुरञ्जनाय च ललितमोहन तिवारी प्रस्तौति एकां रुचिकरां कथाम्। एकदा कश्चन विद्यालयः आसीत् यत्र सर्वे छात्राः संस्कृतं पठन्ति स्म। तेषां मध्ये एकः छात्रः आसीत्, तस्य नाम रामः आसीत्। सः संस्कृतभाषायाम् अत्यन्तं दुर्बलः आसीत्। सः सदा मनसि चिन्तां कुर्वन् आसीत्, किं संस्कृतं पठित्वा लाभः, को संस्कृतभाषायाः उपयोगः। एकदा विद्यालये संस्कृतसप्ताहः आयोज्यते स्म। सर्वे छात्राः संस्कृतनाटकं, श्लोकपाठः, भाषणं च कुर्वन्ति स्म। रामः अस्मिन् आयोजने भागं न ग्रहीतुम् इच्छति स्म, किन्तु तस्य गुरुः श्रीमान् देवव्रतः तं प्रेरयति स्म। गुरुः तम् उवाच, हे राम, संस्कृतं न केवलं भाषा अपितु संस्कारस्य सेतुः। यदि त्वं प्रयत्नं करोषि तर्हि संस्कृतं त्वाम् आत्मविश्वासेन पूरयिष्यति। रामः किञ्चित् प्रेरणां लब्ध्वा एकां कथां संस्कृतभाषायां लिखित्वा भाषणाय सज्जः अभवत्। संस्कृतसप्ताहे सः स्वकथां प्रस्तुतवान्। कथायाः नाम आसीत् सत्यस्य विजयः। तस्य सरला भाषाशैली, मधुरम् उच्चारणं च सर्वैः श्लाघितम्। सर्वे छात्राः, अध्यापकाः च तेन उत्साहिताः। समापनसमये तेन प्रथमं स्थानं लब्धम्। ततः प्रभृति रामः संस्कृतभाषायाः प्रेमी अभवत्। सः न केवलं पाठ्यपुस्तकात् अपितु श्रीमद्भगवद्गीतां, हितोपदेशं, सुभाषितानि च पठितुम् आरभत। गुरुः तं पुनः उवाच, यदा छात्रः शब्दस्य शक्तिं जानाति तदा सः जीवनस्य मार्गं स्वयमेव निर्माति। शिक्षा संस्कृतभाषा केवलं प्राचीना नास्ति, सा जीवनं परिवर्तयितुं शक्नोति। कथयितुं शक्यते यत् यत्र श्रद्धा तत्र सिद्धिः। प्रियाः श्रोतृवृन्दाः, अग्रिमः प्रभागो अस्ति एकं भारतं श्रेष्ठं भारतम् इति। यस्मिन् प्रभागे अस्माकं सहयोगिन्या मुदिता वेताल इत्यनया प्रस्तूयते ऐक्यभावयुतासु भाषासु नानाविध वाक्यानि। प्रथमं वाक्यमस्ति, भारतदेशः उत्सवप्रियो देशः अस्ति। पहला वाक्य है, भारत देश उत्सव प्रिय देश है। गुजराती में भारत पर्व प्रिय देश छे। द्वितीयं वाक्यमस्ति, अत्र धार्मिकोत्सवाः, सांस्कृतिकोत्सवाः, राष्ट्रीयोत्सवाः च सन्ति। दूसरा वाक्य है, यहाँ अनेक धार्मिक, सांस्कृतिक और राष्ट्रीय उत्सव मनाए जाते हैं। गुजराती में અહીંયા અટેલે કે ભારતમાં કેટલાય ધાર્મિક, સાંસ્કૃતિક અને રાષ્ટ્રીય પર્વ મનાવવામાં આવે છે। તૃતીયં વાક્યમસ્તિ, स्वतंत्रता दिवसः, गणतंत्र दिवसः, गांधी जयंती च अस्माकं राष्ट्रीयोत्सवाः सन्ति। तीसरा वाक्य है, स्वतंत्रता दिवस, गणतंत्र दिवस तथा गांधी जयंती हमारे राष्ट्रीय उत्सव हैं। गुजराती में स्वतंत्रता दिवस, गणतंत्र दिवस आने गांधी जयंती अमारा राष्ट्रीय पर्व छे। प्रियाः श्रोतारः, आगता गमनवेला अधुना, किन्तु आगामि सप्ताहे पुनर्मेलिष्यामः इति अस्ति मे वचनम्। तावत्पर्यन्तं भवन्तः सर्वे स्वीय जिज्ञासां प्रतिपुष्टि प्रक्रियाम् अस्मभ्यं प्रेषितुं शक्नुवन्ति। अस्माकम् ईमेल सङ्केतो वर्तते nsdsanskrit@gmail.com इति। नमो नमः।